ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्। ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्। ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्। ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्। ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्। ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्। ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्। ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्। ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्। ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्। ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्। ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्। ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्। ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्। ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्। ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्। ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्। ॐ श्री साई ग्रह महालक्ष्मीये शीघ्रमेव गृहप्रवेशसौभाग्यं देहि माम्।